श्री वेंकटेश स्तोत्रम। हरि ओम। वेंकटेशो वासुदेवः प्रद्युम्नो मीतविक्रमः संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो वेंकटाचलवासिनः सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सलः गोविंदो गोपतिः कृष्ण केशवो गरुडध्वजः वराहो वामनश्चैव नारायण अधोक्षजः श्रीधरः पुण्डरीकाक्षः सर्वं देवस्तुतो हरि श्रीनृसिंहो महासिंहो सूत्राकारः पुरातनः रमानाथो महिर्भर्ता मधुरः पुरुषोत्तमः चोलपुत्रप्रियः शान्तो ब्रह्मादीनां वरप्रदः श्रीनिधिः सर्वभूतानां भयकृद्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावासः श्रीनिवासः श्रियः पतिः अच्युतानन्तगोविन्दो विष्णुवैकटनायकः सर्वदैवकशरणं सर्वदैवकदैवतं समस्तदेवकवचं सर्वदेवशिखामणिः इतीदं कीर्तितं यस्य विष्णोरमिततेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते राजद्वारे पठेत् घोरे संग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत् रोगार्तो मुच्येत रोगात् बन्धो मुच्येत बन्धनात् यद्यदिष्टतमं लोके तस्तत्प्राप्तो न संशयः ऐश्वर्यं राज्यसन्मानं भुक्तिमुक्तिप्रदम् विष्णुलोकैकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा वैकुण्ठमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः।